व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य जनपद शब्दात् क्षत्रियादय इति सूत्रात् आरभ्य पादपूर्तिपर्यन्तं व्याख्यानं भवति। जनपद शब्दात् क्षत्रियादय इति सूत्रस्य व्याख्यानं काशिकाकारः विदधाति। जनपद शब्दः यः क्षत्रियवाची भवति तस्मात् अपत्ये अर्थे अय प्रत्ययः भवति। यथा अत्र पञ्चालदेशीयाः क्षत्रियाः पञ्चालाः, अत्र पञ्चालस्य अपत्यं पुमान् पाञ्चालः। एवं रूपेण अत्र पाञ्चाल इति शब्दः अत्र पञ्चाल इति शब्दः जनपदवाची शब्दः वर्तते, क्षत्रियवाची वर्तते। यदा तदा तस्मात् अपत्यार्थे अञ् प्रत्ययस्य पाञ्चालः इति रूपं भवति। एवमेव इक्ष्वाकु इति शब्दः वर्तते। इक्ष्वाक इक्ष्वाकित्यपि शब्दः जनपदवाची भवति। अत्र यदा क्षत्रियवाचित्वम् इत्यस्य भवति तदा इक्ष्वाकु शब्दादपि इक्ष्वाकोः अपत्यं पुमान् इति विग्रहे अत्र अनेन सूत्रेण अय प्रत्ययः भवति। दाण्डिनायनादि सूत्रेण अत्र निपातनाट्टिलोपे कृते सति ऐक्ष्वाकः इति रूपं जायते। एवमेव विदेहि इति शब्दः, विदेहि इति शब्दः तत्र जनपदवाची भवति, क्षत्रियवाची अपि भवति। तेन विदेहस्य अपत्यं पुमान् वैदेहः इति रूपं जायते। अर्थात एते जनपदवाचिनः शब्दाः यदा क्षत्रिय विशेषे बोधकत्वेन वर्तन्ते तदा एतेभ्यः अपत्यार्थे अय प्रत्ययः भवति इति। अत एव अत्र पाञ्चालः, इक्ष्वाकः, वैदेहः इत्येतानि उदाहरणानि अत्र दत्तानि सन्ति। अत्र प्रश्नः भवति, केवलं क्षत्रियवाची यः शब्दः तस्मात् अपत्येरथे अयसादित्येव सूत्रम् अस्तु, जनपद शब्दः इति कथमत्र दत्तः भवति इति प्रश्नः। एतस्य विषये काशिकाकारः वदति, जनपद शब्दात् इति किं द्रुह्योः अपत्यं द्रौह्यवः। अत्र द्रुह्यु इति शब्दः वर्तते। द्रुह्यु इति शब्दः क्षत्रियवाची वर्तते किन्तु जनपदवाची नास्ति। तेन अत्रापि अञ् प्रत्ययः स्यात्। इष्यते च अत्र अण् प्रत्ययः। अतः अत्र अण् प्रत्ययः भवति, अञ् प्रत्ययः न भवति। द्रुह्योः अपत्यं द्रौह्यवः। अत्र द्रुह्यु शब्दात् अणि सति और गुण इति गुणे
आदिवृद्धोस्त्यां द्रौह्यवः इति रूपस्य एवमेव कुरु इति शब्दः कुरु इति शब्दोऽपि अत्र जातिवाची वर्तते न तु जनपदवाची तेन पुरोः अपत्यं पौरवः इति भवति एवमेव अत्र अणप्रत्यान्तो वा स्यात् अयप्रत्यान्तो वा स्यात् रूपभेदस्तु नास्ति तर्हि कथम् अत्र अयप्रत्ययः बाधितः अणप्रत्ययः कृतः अणप्रत्यये सते तत्र यथा द्रौह्यवः पौरवः इति भवति तथैव अयप्रत्यये सत्यपि तथैव स्यात् किन्तु कारणे किमस्ति तत्र स्वरे भेदः यदा अणप्रत्ययान्तः भवति तदा सः शब्दः अन्तोदात्तः भवति किन्तु चेत् अत्र अयप्रत्ययान्तः स्यात् तर्हि सः आद्युदात्तः स्यात् तथा स्वरे भेदः अतएव अत्र तु स्वरूपभेदः स्वरे भेदस्य सत्त्वात् अत्र तथा कृतं वर्तते क्षत्रियादिति किं क्षत्रियवाचिः भवतु क्षत्रियवाची चेत् न वर्तते ब्राह्मणवाची वर्तते अन्यस्य वाची वा भवति यदा यदा ब्राह्मणस्य पञ्चालस्य ब्राह्मणस्य पञ्चालदेशीयस्य यतोहि अत्र एते शब्दाः अत्र ये वर्तन्ते अत्र जनपदवाचिनः ते क्षत्रियवाचिनः कथं भवन्ति ब्राह्मणवाचिनः वा कथं भवन्ति इति तावत् विचारणीयं वर्तते यतोहि जनपदवाची शब्दः तु जनपदवाची एव स्यात् क्षत्रियवाची शब्दः यः वर्तते क्षत्रियवाची एव स्यात् तर्हि कथम् अत्र जनपदवाचिनः ये शब्दाः यदा क्षत्रिये वर्तन्ते तदा तेभ्यः अत्र नारायण अयप्रत्ययः भवति अत्र एतत् कथनं कथम् अस्ति अत्र प्रश्नः भवति अत्र एतस्य कारणमिदमस्ति ये जनपदवाचिनः शब्दाः वर्तन्ते तेभ्यः जनपदवाचिनः शब्देभ्यः यदा कश्चन प्रत्ययः भवति यथा अत्र एवं तस्य निवासः इति यदा पञ्चालः जनपदः निवासः अस्ति इति विग्रहे अत्र तस्य निवासः इति सूत्रेण पञ्चाल इति शब्दात् अत्र पञ्चालः निवासः अस्य क्षत्रियस्य तस्मात् अत्र अणप्रत्ययः तस्य च जनपदे लुप् इति सूत्रेण अत्र लुप् भवति तेन पञ्चाल इति शब्दः क्षत्रियवाची भवति एवमेव अन्ये ये शब्दाः सन्ति इक्ष्वाकु इति शब्दः विदेह इति शब्दः एतेषामपि तथैव स्वरूपं भवति अत्र तस्य निवातः हि सूत्रेण एवमेव अत्र समेषां जनपदवाचिनां तथैव वर्तते तस्य निवासः इति सूत्रेण अत्र विहिताया अणप्रत्ययः तस्य जनपदे लुप् इति सूत्रेण लुपि सति अयं पञ्चालशब्दः यद्यपि जनपदवाची तथापि अणप्रत्ययान्तत्वात् स क्षत्रियवाची भवति एव इक्ष्वाकु इति शब्दः विदेह इति शब्दः एवं भूतेभ्यः शब्देभ्यः जनपदवाचिभ्यः जनपदवाचिशब्देभ्यः यदा ते क्षत्रियवाचिनः भवन्ति तदा तेभ्यः अपत्यार्थे अण् प्रत्ययः भवति किन्तु यदा सः एव शब्दः पञ्चालिशब्दः पञ्चालः निवासः अस्य ब्राह्मणस्य इति कृत्वा अत्र पञ्चालशब्दः यदा ब्राह्मणे भवति विदेशशब्दः ब्राह्मणे भवति मगधशब्दः ब्राह्मणे भवति तर्हि तत्र अण् प्रत्ययः न भवति अपि तस्मात् तत्र तस्य निवासे सूत्रे अण् प्रत्ययः भवति अतः पञ्चालानां तत्र पञ्चालस्य अपत्यं पाञ्चालिः वैदेही इति भवति क्षत्रिय समान शब्दात् जनपद शब्दात् तस्य राजन्यपत्यवत् इति वार्तिकं वर्तते पंचालानां राजः पांचालः क्षत्रिय समान शब्दात् जनपद शब्दात् क्षत्रिय समान वाची यः जनपदवाची शब्दः वर्तते तत्र राजन्यपत्यवत् तत्र राजनी अर्थात् राज्ञी
अत्र अपत्यवत् भावः भवति अर्थात् अपत्यवत् प्रत्ययः पाञ्चाला न पाञ्चाला अत्रापि प्रत्ययः भवति वैदेहः भवति मागधः भवति इति सर्वत्र तथैव बोध्यते। इत्थं जनपद शब्दाक्षत्रियादय इति सूत्रस्य व्याख्यानं काशिकाकारेण सम्यक्तया अत्र कृतवान्। एतस्मिन् विषये वयम् अग्रे तावत् पश्यामः। भाष्यग्रन्थं भाष्ये कीदृशः विचारः अत्र उपस्थापितः। भाष्यकारः तत्र वार्तिकं कथयति क्षत्रियादेकराजा संघप्रतिषेधार्थम्। क्षत्रियात् एक राजात् एक राजात् इत्यस्य किं तात्पर्यम्? एकश्चासौ राजा इति एक राज शब्दः अर्थात् अत्र एक राजा कः भवति? क्षत्रियः भवति। तो क्षत्रियः एक राजा भवति। तेन एक क्षत्रियवाचिनः एव अत्र प्रत्ययः भवति, न तु बहुत संख्यायुक्त क्षत्रियवाचिनः भवति इति एतस्य एकराज शब्दस्य अर्थः। तेन क्षत्रियात् एक राजास् अत्र कार्यं भवति अर्थात् अयं प्रत्ययः भवति संघ प्रतिषेधार्थं। संघवाचिनः ये जनपदवाचिनः क्षत्रियवाचिनः शब्दाः वर्तन्ते तेभ्यः न भवति इत्यर्थः। तो क्षत्रियात् एक राज इति वक्तुं किं प्रयोजनं? संघ प्रतिषेधार्थं। संघान् मा भूत् पुत्र यथा पंचालानाम् अपत्यम्। पंचालः निवासः येषां ते पंचालाः अत्र बहुत्वं वर्तते अर्थात् पंचालदेशीयाः समेपि क्षत्रियाः। तर्हि एवं भूता बहुत्ववाचिकः संघवाचिकः यः पंचाल शब्दः क्षत्रिय संघवाचिकः वर्तते तस्मात् अयं प्रत्ययः न भवति, केवलम् एकस्य कृते भवति। पंचालानाम् अपत्यम् अत्र एवं विदेहानाम् अपत्यम् अत्र न भवति। एवं रूपेण व्याख्यानम् एतस्य करणीयम् इति प्रश्नः या एवं रूपेण तत्र विचारः कश्चन पूर्वपक्षत्वेन उपस्थापितः वार्तिककारेण भाष्यकारेण च। तत्र कारणमित्थमस्ति यथैव एकः क्षत्रियः पञ्चालस्य तथैव बहवः अपि क्षत्रियाः पाञ्चालः भवितुमर्हन्ति। तर्हि बहुत्वविषयेऽपि अत्र अयं प्रत्ययः प्रसङ्गः भवितुमर्हेत्। अस्माद् हेतोः क्षत्रियात् एकराजात् तत्र संघप्रतिषेधार्थम् इत्थं वक्तव्यम्। इत्थं तत्र सूत्रे व्यवस्था करणीया। भाष्यकारः पृच्छति भवतां कथनम् उचितं प्रतीयते तर्कसङ्गतं च, किन्तु कथयतु तत्तर्हि क्षत्रियादेकराजात् इति जनपद शब्दात् क्षत्रियादय इत्यत्र जनपद शब्दात् क्षत्रियादेकराजादय एवं रूपेण सूत्रं करणीयं स्यात्। तत्तर्हि वक्तव्यं। भाष्यकारः समादधाति न वक्तव्यम्। अर्थात् तत्र एक राजात् इति कथनस्य आवश्यकता नास्ति। तर्हि कथं तत्र स्यात्? न हि अन्तरेण बहुषु लुकं पञ्चाला इत्येतद् भवति। अत्र पञ्चालाः इति बहुत्वविवक्षायाम् अत्र पञ्चालित रूपं कथं स्यात्? यतो हि बहुत्वविवक्षायाम् अपि लुक् यदा भवेत् तथैव तथा भवितुमर्हति। अत्र लुक् विधायकं यत् सूत्रं वर्तते जनपदे लुक् तत्सूत्रं किं कथि? जनपदे वाच्ये चातुरार्थिकस्य लुक् भवति। अत्र लुक् कार्यं यद् वर्तते तत्र एकत्वे एव भवति, बहुत्वेन भवति। यतो हि तत्र लुप् युक्तिवद् व्यक्तिवचने इति सूत्रं वर्तते। लुप् सति व्यक्तिवचने अस्तः पञ्चालानि जनपदः पाञ्चालः एवं तत्र बहुत्वे भवति, किन्तु तत्र लुक् न भवति। तेन रूपेण अत्र लुक् वचनं भवति। तत्र एव अत्र उच्यते न हि अन्तरेण बहुषु लुकं पञ्चालः इत्येतद् भवति। अर्थात् पञ्चालापत्येषु एकः पञ्चालशब्दः तद्राजस्य अयः बहुषु लुप्तत्वात् तद्राजस्य विषये तत्र बहुषु बहुत्वविवक्षायां तत्र अय प्रत्ययस्य लुप् भवति। न हि अन्तरेण बहुषु लुकं पञ्चालः इत्येतद् भवति। यस्तस्मात् उत्पद्यते यु प्रत्ययः स स्यात्। यः तस्मात् उत्पद्यते यु प्रत्ययः तस्य प्रसङ्गः स्यात्। यु प्रत्ययस्य च यु प्रत्ययश्चेत् तस्य लुक् स्यात्।
तस्मिश्च अलुग् भविष्यति, तत्र तस्मिश्च अलुग् भविष्यति इति अत्र भाष्यकारः प्रतिपादयति। अग्रे तावत् विचार्यते इदं तर्हि शौद्रकाणाम् अपत्यं मालवानाम् अपत्यम् इति अत्रापि स्यात्। अत्रापि अत्र शौद्रक्यः मालव्यः इति स्यात्। अत्र यः प्रत्यय कृते शक्यते इति नैतत् तेषां दासे वा भवति कर्म करे वा भवति। अत्र शौद्रव्यः शौद्रक्यः मालव्यः इति न तत् नैतत् तेषां दासे भवति इति अत्र एवं प्रयोगः। यतोहि कारणं किमस्ति, तेषामेव कस्मिंश्चित् भवति, यावता तेषामेव कस्मिंश्चित् यस्तावत् उत्पद्यते स युव प्रत्ययः स्यात्। एवं युव प्रत्यय चेत् तस्य लुक् स्यात्। तस्मिंश्च अलुग् भविष्यति, अर्थात् गोत्रे लघुच् इति सूत्रेण अत्र गोत्रे अत्र अलुग् भविष्यति। एवं रूपेण अत्र एतद् विषये तत्र कैयटः भाष्यमेतद् व्याख्याति नहि अन्तरेण इति यः ग्रन्थः वर्तते, भाष्यग्रन्थः नहि अन्तरेण बहुश्रुतुकं पञ्चालाः इत्येतद् भवति। एतद् विषये अत्र कैयटः लिखति पञ्चालापत्येषु यौकः पञ्चालशब्दः तद् राजस्य अयः बहुषु लुप्तत्वात् तत्र पञ्चालाः ये भवति पाञ्चालाः इति न भवति। अग्रे तावत् यः ग्रन्थः यः तस्मात् उत्पद्यते युक् प्रत्ययः स स्यात् युक् प्रत्ययश्चेत् तस्य लुक् तस्मिंश्च अलुक् भविष्यति इति यः ग्रन्थः तत्र विषये भवति। क्षत्रियार्षयितः इत्यनेन अत्र तस्य लुक् भवति। यतोहि अत्र एतत् यत् सूत्रं वर्तते अत्र क्षत्रियार्षयितो यूनि लुगणियो इति सूत्रम् अत्र वर्तते। ण्य प्रत्ययान्तात् क्षत्रिय गोत्र प्रत्ययान्तात् ऋष्यभिधायिनः गोत्र प्रत्ययान्तात् इतश्च परयोः युवाभिधायिनोः अणयोर् लुक् भवति। अत्र लुक् प्रत्ययः भवति। तेन कौरव्यः पिता कौरव्यः पुत्रः श्वाफल्कः पिता श्वाफल्कः पुत्रः वासिष्ठः पिता वासिष्ठः पुत्रः एवं रूपेण अत्र एते प्रयोगाः तत्र उक्ताः सन्ति। ण्यक्षत्रियार्षयितो इति सूत्रेण ण्यक्षत्रियार्षयितो यूनि लुगणियोः इति सूत्रेण अत्र यु प्रत्ययस्य लुग् भवति। तस्मिंश्च अलुग् भविष्यति। तस्मिंश्च गोत्रे अलुगचि इति सूत्रमग्रे वर्तते। तस्मात् तत्र अलुक् स्यात्। तेन पाञ्चालः इति न भवितुमर्हेत्, पञ्चालः इति न भवितुमर्हेत्, पाञ्चालः इत्येव स्यात् इति तस्य तात्पर्यं वर्तते। अग्रे तावत् अत्र इदं तर्हि क्षौद्रकाणाम् अपत्यं मालवानाम् अपत्यम् अत्र एतद्विषये अत्र कथयति। अत्र एतस्मिन् विषये अग्रेपि तत्र कैयटः व्याख्याति। तत्र वार्तिककारस्य अभिप्रायमाहौ अस्ति वार्तिकारम्भे बहुवचनान्तादेव प्रत्ययः स्यात् नो एकवचनान्तात्। जनपदे हि बहुवचनान्ताः पञ्चालशब्दो वर्तते तस्यैव जनपद समान शब्दत्वं क्षत्रियवृत्तित्वं च तेन गृह्यते। भाष्यकारः अत्र कथयति प्रातिपदिकस्य जनपद समान शब्दत्वं ग्राह्यं न सुबन्तस्य एकवचनान्तात् प्रत्ययः के निवार्यते। अर्थात् अत्र एकवचनान्तः
जनपद समानवाची क्षत्रियवाची शब्दः गृह्यते इति भाष्यकारस्य तात्पर्यम्। अग्रे तावत् अत्र इदं तर्हि क्षौद्राणामपत्यं मालवानाम् अपत्यम् इति भाष्यग्रन्थम् आदाय तत्र कैयटः कथयति क्षौद्रकस्य राज्ञः भृत्या अपि क्षत्रियाः क्षौद्रकाः उच्यन्ते। अत्र क्षौद्रकस्य राज्ञः भृत्या अपि क्षत्रियाः क्षौद्रकाः उच्यन्ते। ततश्च अपत्यापत्य संबंधाभावात् गोत्र युवाश्रयकार्याभावात् अनिश्यमाणोऽपि तद्राजः ह्यङ् प्रत्ययः अत्र प्राप्नोति। तदर्थम् अत्र एवं भूतः विचारः कृतः वर्तते। अग्रे तावत् यद् यः भाष्यः नैतत्तेषां दासे वा भवति कर्मकरे भवति अत्र क्षौद्रक्यः मालव्यः इति न नैतत्तेषां दास तेषाम् अर्थात् क्षौद्रकानां मालवानां क्षत्रियाणां दाशे कर्मकरे वा अत्र अयं क्षौद्रक्यः मालव्यः इति प्रयोगः न भवति इत्यर्थः। मुख्यावृत्त्या दाशेषु वृत्त्यभावात् अत्र उपचारार्थात् तथा प्रत्ययः भवितुमर्हति अर्थात् तत्र तथा आरोपणात् तथा भवितुमर्हति इति कथनस्य आशयः। अग्रे तावत् भाष्यग्रन्थः वर्तते अथ क्षत्रियग्रहणं किमर्थम् यत् एतत् सूत्रं वर्तते जनपदशब्दः क्षत्रियादयः अत्र क्षत्रियशब्दस्य ग्रहणस्य का आवश्यकता इति प्रश्नः अत्र भवति। तदा उच्यते इह माभूत् विदुः नाम ब्राह्मणः तस्य अपत्यं वैदेही अत्र ऐ प्रत्ययः न स्यात् अत्र हि अपत्यार्थे अतः सूत्रेण इह प्रति वैदेही इति प्रयोगः भवति। क्षत्रियग्रहणानर्थके चोक्तम् क्षत्रियग्रहणस्य अनानर्थके अत्र उक्तम् किमुक्तम् एकं तावत् उक्तं बाह्वादि प्रभृति येषां दर्शनं गोत्रभावे लोके ततः अन्यत्र तेषां प्रतिषेधः अर्थात एकं तावत् उक्तं बाह्वादि प्रभृतिषु येषां दर्शनं बाह्वादि गणपठितेषु यत्र तेषां येषां दर्शनं वर्तते गोत्रभावे लौकिके ततः अन्यत्र तेषां प्रतिषेधः वर्तते सर्वेषां प्रतिषेधः न भवति इत्यर्थः। अपर उक्तम् अनभिधानात् तत्र न भवति एवं रूपेण अत्र तथा विचारः अत्र मतान्तरेण विहितः वर्तते। अग्रे तावत् वार्तिकग्रन्थः भवति क्षत्रिय समान शब्दात् जनपदात् तस्य राजन्यपत्यवत् क्षत्रिय समान शब्दः यः जनपदवाची वर्तते राजन्यपत्यवत् तस्मात् प्रत्ययः भवन्ति यथा पञ्चालानां राजः पाञ्चालः अत्र एवमेव पुरूणां राजः पौरवः अत्र पुरुशब्दात् अत्र अण प्रत्ययः भवति पौरवः इति जायते। पाण्डुशब्दात् तत्र ड्यण् प्रत्ययः भवति तेन पाण्डोः अपत्यादिकं पाण्ड्यः इति एवं जायते। अत्र बहुवादि प्रभृति येषां दर्शनं लोके गोत्रभावः इति वचनात् युधिष्ठिरादि पितुः पाण्डोः अग्रहणात् तद्वाचिनः पाण्डवः इत्येव तत्र भवन्ति एवं रूपेण अत्र समाहितम्। अत्र युधिष्ठिरादि पितुः इति कैयट ग्रन्थम् आदाय नागेशः कथयति संज्ञाशब्दत्वेन जनपद स्वामित्वेन तत्समान शब्द क्षत्रिय जाति विशेषात् विशेषवाचि पाण्डु शब्दापेक्षया अस्य पाण्डुत्व गुण योग निमित्तत्वेन अप्रसिद्धत्वात् अर्थात पाण्डु शब्दस्य पाण्डु इति नाम तत्र रोग विशेष कारणात् तत्र तस्य जातः आसीत् तस्मात् हेतोः सः तेन रूपेण क्षत्रियवाचित्वेन अत्र पाण्डु इति शब्दः न प्रसिद्धः इति कृत्वा अत्र पाण्डुत्व गुण योग निमित्तकात् अत्र पाण्डु शब्दस्यत्वात् तत्र पाण्डवः इत्येव भवति किन्तु पाण्ड्यः इति न भवति अर्थात् तत्र ड्यण् प्रत्ययः न जायते। तो एवं भूयान् विचारः अत्र भाष्यकारेण एतस्य सूत्रस्य विषये विहितः। अग्रे तावत् सूत्रं वर्तते द्वय मगध कलिंग सूर मसादण एतद् विषये
अत्र काशिकाकारः वदति जनपदशब्दात् क्षत्रियाभिधायिनः द्व्यचः मगध कलिंग सूरमस इत्येतेभ्यश्च अपत्ये अण् प्रत्ययः भवति। पूर्वसूत्रेण तत्र अञ् प्रत्ययः कथितः आसीत्, तदनन्तरं शाल्वगन्धारिभ्यां च इति सूत्रेणापि तथैव विहितमासीत्। अधुना एतत् सूत्रं कथयति यत् अण् प्रत्ययः भवति, तस्मात् यः जनपदवाची शब्दः वर्तते किन्तु क्षत्राभिधायी भवति, क्षत्रियाभिधायी भवति यथा क्षत्रियवाची भवति। तत्र एवं भूतः शब्दः कीदृशः स्यात्, यः द्व्यच स्यात्, अथवा तत्र मगध शब्दः भवेत्, कलिंग शब्दः भवेत्, सूरमस इति शब्दः स्यात्। तर्हि एतेभ्यः तत्र द्व्यच्भ्यः मगध कलिंग सूरमस शब्देभ्यः अपत्ये अण् प्रत्ययः भवति। अयम् अञ् प्रत्ययस्य वादः यथा अंग इति शब्दः द्व्यच् वर्तते, अंगः जनपदः, अंगः निवासः अस्य इति निवासः इति सूत्रेण अण् प्रत्यये कृते सति अंगः इति भवति। अत्र जनपदे लुप् इति सूत्रेण लुग्स्यति, अंग इति शब्दः क्षत्रियवाची भवति, तस्य अंगस्य अपत्यं पुमान् इति विग्रहे अनेन सूत्रेण तत्र अण् प्रत्यये कृते सति आङ्गः इति रूपं सति। एवमेव बंग शब्दः, पुण्ड्र शब्दः, सुह्य शब्दः, एते द्व्यच शब्दाः जनपदवाचिनः भवन्ति। जनपद क्षत्रियवाचिनः, जनपदवाचिनः अनन्तरं क्षत्रियवाचिनः भवन्ति। तेभ्यः सर्वेभ्यः अत्र अनेन सूत्रेण द्व्यच्त्वात् तत्र अण् प्रत्यये सति आङ्गाः बाङ्गाः पौण्ड्राः सौह्यः इति रूपम् अत्र भवति। आङ्गः बाङ्गः पौण्ड्रः सौह्यः एकवचने एव भवति। एवं मगध शब्दात् तत्र मगधस्य अपत्यं पुमान्, मागधः कलिङ्गस्य अपत्यं पुमान् कालिङ्गः, एवमेव सूरमसस्य अपत्यमां सौरमसः। अत्र राजिन्येव, अतएव तस्य राजिनी इत्येव आङ्गो राजा, आङ्गः राजा अर्थात् अंगदेशीयः राजा भवति। एवं रूपेण एतस्य सूत्रस्य व्याख्यानम् अत्र काशिका ग्रन्थे वर्तते। भाष्यकारः अपि यत्र विचारयति आण्य व्ययं ण्येयो विप्रतिषेधेन, अत्र अण् प्रत्ययः यं ण्य इय इत्येते भवन्ति विप्रतिषेधे, अर्थात अण् प्रत्ययं परत्वात् अत्र यं प्रत्ययः अर्थात ञकारोत्तर यकारोत्तर अकारोत्तर ङकारः एवं रूपेण अनुपूर्वी यं एवं ण्यो एवं इय इत्येते प्रत्ययाः अत्र प्राप्ताः भवन्ति विप्रतिषेधेन। कथं विप्रतिषेधः? विप्रतिषेधो नाम अन्यत्यान्यतलब्धावकाशो एकस्मिन् युगपत्प्रवृत्तिः विप्रतिषेधः। तर्हि विप्रतिषेधस्य सत्वात् परत्वात् तत्र कार्यं भवति। यदा तत्र अण् प्रत्ययस्य अवकाशः भवति, आङ्गः वाङ्गः पूर्वं दर्शितः वर्तते। एवं यं प्रत्ययस्य अवकाशः वर्तते, आम्बश्य अम्बष्ठ इति शब्दात् सुवीर इति शब्दात् तत्र यं प्रत्ययः भवति। तत्र अम्बष्ठ शब्दात् सुवीर शब्दात् तत्र यं प्रत्यये कृते सति आम्बष्ठः सौवीर्यः इति रूपं जायते। अत्र दारु इति शब्दात् उभयोः प्राप्तिः वर्तते, अण् प्रत्ययस्य प्राप्तिः वर्तते, यं प्रत्ययस्य प्राप्तिः वर्तते। किन्तु अत्र किं जायते? परत्वात् अत्र अण् प्रत्ययं प्रभात अत्र यं प्रत्ययः भवति, तेन दार्यः इति रूपं जायते। एवं ण्य प्रत्ययः अत्र निचक शब्दात् ण्य प्रत्ययस्य अवकाशः भवति, तेन नैचक्यः इति रूपं जायते। अण् प्रत्ययस्य अवकाशः तत्र तावत् आङ्गः वाङ्गः इत्यत्र वर्तते, एवं मागधः इत्यत्र वर्तते। इह उभयोः प्राप्तिः भवति। नीप् इति शब्दः वर्तते, द्व्यच् इति आदाय अत्र अण् प्रत्ययस्य प्राप्तिः वर्तते, ण्यो प्रत्ययस्यापि प्राप्तिः भवति। तर्हि अत्र किं जायते? ण्यो प्रत्ययः तत्र विप्रतिषेधेन परत्वात् तेन नैप्यः इति रूपं जायते। एवं ईय प्रत्ययस्य अजमीड् इति शब्दः वर्तते, अज क्रन्द इति शब्दः वर्तते,
अत्र अपत्यार्थे अत ई सूत्रेण ई प्रत्यय से आज मीढी आज क्रंदी इति रूपं भवति। अत्र किं जायते अण प्रत्ययस्य अवकाशः तावत् आंगः मांगः इत्यस्तेव। अत्र बुध इति शब्दात् उभयोः प्राप्तिः वर्तते। अण प्रत्ययस्यापि प्राप्तिः वर्तते, इय प्रत्ययस्यापि प्राप्तिः वर्तते। अत्र इय प्रत्ययः भवति तत्र विप्रतिषेधेन अर्थात् परत्वात् भवति। एवं अत्र एते व्यङ्ग्य इय इत्येते प्रत्ययाः अण प्रत्ययं परत्वात् विप्रतिषेधे सति परत्वात् आदित्वा तत्र भवन्ति इति एवं रूपेण एतेषां विषयः अत्र उपस्थापितः भाष्यकारेण। अत्र एतद् विषये अग्रे तावत् भाष्यकारः समादधाति व्यङ्गः कुरुणादिभ्यो ण्यः व्यङ्गः कुरुणादिभ्यो ण्यो प्रत्ययः भवति विप्रतिषेधेन। अर्थात यत्र व्यङ् प्रत्ययः तत्र कुरुणादिभ्यो ण्यः इति सूत्रेण अत्र ण्य प्रत्ययः भवति तत्र विप्रतिषेधने। यथा व्यङ् इत्यस्य अवकाशः आचन्त्यः कौन्त्यः इत्यवर्तते एवं ण्यस्य स एव अर्थात् ण्य प्रत्यय इत्यस्य अवकाशः तत्र सः एव सः अर्थात् तत्र यः पूर्वं प्रदर्शितः ण्य प्रत्ययस्य अवकाश विषये अत्र तत्र नैप्यः इति रूपं स अत्र भवति। एवं नैषः इति जनपदः तस्मात् उभयं प्राप्नोति। नैष इति ण्य प्रत्ययः प्राप्नोति एवं अण प्रत्ययः प्राप्नोति। तो ण्यो प्रत्ययः अत्र भवति विप्रतिषेधेन नैष्यः इति रूपं जायते। एवं रूपेण अत्र पृथक्तया नूतनतया व्याख्यानम् एतत् सूत्रस्य भगवता भाष्यकारेण अत्र उपस्थापितम्। अग्रे तावत् सूत्रं वर्तते कम्बोजाल्लुक्। कम्बोजाल्लुक् इति यत् सूत्रं वर्तते तत् सूत्रम् अत्र व्याख्याति काशिकाकारः कथयति जनपद शब्दः यः क्षत्रियवाची कम्बोज इति शब्दः वर्तते तेन जनपदः शब्दः क्षत्रियादय इति सूत्रेण विहितः यः अय प्रत्ययः कम्बोज शब्दात् तस्य लुग् भवति अर्थात् कम्बोजात् प्रत्ययस्य लुग् भवति। यथा अत्र कम्बोजी शब्दः कम्बोजः जनपदः अस्य इति विग्रहे अत्र पूर्वं तस्य निसोस्य निवासः इति सूत्रेण अत्र अणप्रत्ययः तस्य जनपदे लुग् भवति। अनन्तरं कम्बोजस्य अपत्यं पुमान् इति विग्रहे अत्र द्व्यस् मगध कलिंग सूर न क्षत्र क्षमतां जनपदस्य क्षत्रियादय इति सूत्रेण अत्र अय प्रत्ययस्य प्राप्ति अय प्रत्ययः भवति तस्य कम्बोजाल्लुक् इति सूत्रेण लुग् विधीयते। एवं तेन कम्बोजः इत्येव रूपं सिद्ध्यति। कम्बोजादिभ्यः लुग् वचनं चोलाद्यर्थम्। अत्र एक वार्तिकारः वार्तिकं कथयति। अत्र कम्बोजादिभ्यः यद् लुग् वचनम् अत्र कम्बोजाल्लुक् इति सूत्रेण कृतं वर्तते तत् किमर्थं वर्तते चोलाद्यर्थम् अर्थात् चोलादि शब्दानां साधुत्वार्थं। यथा कम्बोजः चोलः केरलः शकः यवनः एतेभ्यः शब्दाः सन्ति तत्र सर्वत्र तथा भवति। तो कम्बोजादिभ्यः अत्र इति वक्तव्यं को लुग् वचनं तेन कम्बोजः कम्बोजस्य अपत्यं चोलस्य अपत्यं केरलस्य अपत्यं शकस्य अपत्यं यवनस्य अपत्यं इति सर्वत्र अत्र यः प्रत्ययः तस्य कम्बोजाल्लुक् इति सूत्रेण लुग् भवति। तस्य राजन्यत्येव कम्बोजो राजा एवं रूपेण एतस्य व्याख्यानं कम्बोजाल्लुक् इति सूत्रस्य अत्र काशिकाकारेण विहितम्। अत्र अधिकः विचारः तस्मिन् सूत्रे भाष्यग्रन्थे नास्ति। कम्बोजादिभ्यः लुग् वचनम् अत्र चोडाद्यर्थम् अत्र एवं रूपेण अत्र कृतं वर्तते। अत्र काशिकाकारः अत्र पाठभेदं मन्यते। सः चोलाद्यर्थम् इति तत्र लिखितवान्।
अत्र तु भाष्यकारः चोडादिभ्यः चोडाद्यर्थमिति लिखितवान्। तत्र डकारे लकारे च भेदः, तत्र पाठभेदः विहितः वर्तते इत्यपि ध्यातव्यं वर्तते। कम्बोजादिभ्यः लुग् वक्तव्यः किं प्रयोजनं चोडाद्यर्थम्, अर्थात् केवल कम्बोज शब्दात् एव लुग् न भवति, अपि तु कम्बोजादि इति वक्तव्यं। कम्बोजादिगणे ये शब्दाः वर्तन्ते चोड कडेर केरल प्रभृतयः तेभ्यः अपि विहितः यः अण् प्रत्ययः तस्य लुग् भवति। अत्र अण् प्रत्ययः तत्र तेनैव पूर्वसूत्रेण जनपदशब्दः क्षत्रियादय इत्यनेन अत्र भवति, तस्य कम्बोजा लुक् इति सूत्रेण अत्र लुग् भवति। अत्र वार्तिकारानुसारेण भाष्यकारानुसारेण अत्र कम्बोजादिभ्यो लुक् इति सूत्रस्य स्वरूपं स्वीकरणीयम् अनेन ज्ञायते। एवं रूपेण अत्र कम्बोजा लुक् इति सूत्रस्य व्याख्यानं सम्पद्यते। अग्रे तावत् सूत्रं भवति अतश्च। अतश्च इति सूत्रविषये काशिकाकारः एतस्य व्याख्यानं विदधाति। स्त्रियाम् अत्र अनुवर्तते, स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रात् अत्र स्त्रियाम् इत्यस्य अनुवृत्तिर्भवति। तेन एतत् सूत्रस्य अर्थः भवति अकार प्रत्ययस्य तदराजस्य स्त्रियाम् अविधेयायां लुग् भवति। अर्थात् एवं भूतः स्त्रीलिंग शब्दः यस्मात् तदराजस्य स्त्रियां विहितः या स्त्रियां विधेयायां विहितः यः अकार प्रत्ययः अर्थात् अमात्र प्रत्ययः तस्य लुग् भवति। अकार इत्युक्ते ह्रस्व अकारः। अत्र तकारः इति किमर्थः अत्र अतश्च इति तकारः कथम् अत्र दत्तः वर्तते इति प्रश्नः भवति। तदा उच्यते तकारः विस्पष्टार्थः, अर्थात् स्पष्टार्थानां विशेषरूपेण स्पष्टार्थम् अत्र सम्यक्तया तस्य ज्ञानार्थं वर्तते। असति हि तस्मिन् अस्य इति निर्देशः स्यात्, ततश्च सन्देहः स्यात् किम वर्णनिर्देशः आहुष्यते इदम् इति विषये अत्र विशिष्टज्ञानार्थम् अत इत्येन अकारस्य ग्रहणं ह्रस्वकारस्य ग्रहणं वर्तते। एवं रूपेण अत्र तथा स्वरूपम् अत्र कृतं भवति। अतः अत्र सूरशेन शब्दात् मद्र शब्दात् दरत शब्दात् अत्र यः प्रत्ययः भवति तस्य लुग् भवति। स्त्रीत्वविवक्षण अकारान्त तत्र ङीपि तत्र ङीपि सति अत्र शूरसेनि इति भवति, तत्र मद्री इति भवति, दरत इति भवति। अत्र अवन्त्यादिभ्यो लुग् वचनात् तदन्त विधि अत्र नास्ति। अवन्त्यादिभ्यो अत्र लुग् कथनात् अत्र तदन्त विधि न भवति इति काशिकाकारः व्याख्याति। तेनेह न तेन आम्बष्ठ्या सौवीर्या अत्र न भवति किमपि अन्यत् कार्यम्। एवं रूपेण एतस्य व्याख्यानं काशिकाकारेण विहितं वर्तते। वयं पश्यामस्तावत् एतत् सूत्रस्थं भाष्यग्रन्थं। भाष्यकारः अत्र किं विचारयति? अत्र प्रश्नः एव भवति, इह कस्मान् न भवति अम्बष्ठ्या सौवीर्या, यतो हि अम्बष्ठस्य सुवीरी शब्दः ह्रस्वकारान्तः शब्दः वर्तते। अत्र अकारः अस्ति, अस्मात् हेतुः अत्रापि कार्यं स्यात् इति धिया प्रश्नः। अत्र भाष्यकारः कथयति अत इत्युच्यते, अतस्य इत्यत्र अकारः कथ्यते, न एषः अकारः। अत्र अकारः नास्ति, आकारः वर्तते, दीर्घाकारः वर्तते। तदन्त विधिना प्राप्नोति, तदन्त विधिना अत्र तत्कार्यं स्यात्। अतः उत्तरं पठति अत इति तदन्त ग्रहणम् अवन्त्यादिभ्यो लुग् वचनात्। अत इति यत् तदन्तस्य ग्रहणं क्रियते तदन्तस्य अग्रहणं, तदन्तस्य ग्रहणं न भवति। किं कारणम्? अवन्त्यादिषु लुग् वचनं, यत् अवन्ति इत्यादिषु लुग् वचनं वर्तते, तो अत्र यद अवन्त्यादिभ्यः लुकं शास्त्र ज्ञापयति आचार्यः, न अत्र तदन्त विधिर्भवति, अत्र तदन्त विधिर्न भवति। वर्षादिभ्यो लुग् वक्तव्यः, वर्षादिगण पठितेभ्यः शब्देभ्यः अपि विहिताया यत् कार्यं तस्यापि लुग् भवति। अनेन सूत्रेण विधेयतेन परशुः रक्षाः आसुरी एते शब्दाः अत्र सिद्ध्यन्ते। अत्र कार्यं कथं भवति? परशु इति विषये अत्र कैयटः कथयति, परशोः अपत्यं स्त्री इति विषये
द्यज मगध इत्यादि सूत्रेण अत्र अण प्रत्ययः अतश्च इति सूत्रेण लुग् भवति तेन परशुः इत्येव रूपं सिद्ध्यति। परश्वद् यौधेयादिभ्यो अणयौ इति स्वार्थे अत्र अण प्रत्ययः इति जायते। तस्य भिन्न प्रकारत्वात् लुग् अप्राप्तः अनेन वचनेन अत्र विधीयते। ततश्च ऊङ् उतः इति ऊङ् भवति तेन ऊङ् शत्यत परशुः इति रूपं वर्तते। एवं रक्षस इति शब्दः, रक्षस शब्दः अपि क्षत्रिय विशेषवाची भवति। यद्यपि साम्प्रतं रक्षसवाचिनः क्षत्रियाः न वर्तन्ते, न दृश्यन्ते, तद् पूर्वम् आसन्। तो रक्षा क्षत्रिय विशेषः तस्य अपत्यं स्त्री इति विग्रहे अत्र अपि लुकि कृते अतस्य सूत्रेण स्त्रियावधायिका तत्र सुलोके कृते दीर्घत्वे च रक्षा इति शब्दः भवति। अत्र रक्षो इति शब्दः नास्ति, रक्षा इत्येव शब्दः, रक्षाः इत्येव शब्दः भवति। एवम् असुरी इति शब्दः, असुर शब्दात् स्त्रियाम् अपत्ये लुक् भवति, ततः अण प्रत्ययः तस्यापि लुकि कृते अति जाति लक्षणः अत्र जातिरस्यादयो धाति सूत्रेण अत्र पुनः ङीन् प्रत्यय कृष्यते असुरी इति रूपं जायते। अग्रे तावद् वार्तिकं भवति यौधेयादि प्रतिषेधो ज्ञापकः पार्श्वादिलुकः। यौधेयादि प्रतिषेधः यदयं न प्राच्य भर्गादि यौधेयादिभ्यः इति सूत्रं यद्वर्तते यत् अत्र प्रतिषेधं शास्ति तद्ज्ञापयति आचार्यः यत् पार्श्वादिभ्यः लुक् भवत्येव। तो पार्श्वादिभ्यः लुकः ज्ञापकम् एतत् प्राच्य भर्गादि यौधेयादिभ्यः इति सूत्रेण विहितः यः प्रतिषेधः स एव अत्र तथा ज्ञापयति। अत्र एतद्विषये कैयटः अपि कथयति यदि पाञ्चमिकस्यापि तद्राजस्य अतस्य इति लुक् न स्यात् तदा युधादिभ्यः विहितस्य अयः लुक् प्रतिषेधम् अनर्थकमेव स्यात्। युधायाः अपत्यं स्त्री अत्र यौधेया जचः इति सूत्रेण अत्र ढक् प्रत्ययः भवति। ततः स्वार्थे अयं प्रत्ययः तस्य लुकि प्रतिषिद्धेयन्तलक्षणे ङीन् प्रत्यये कृते सति अत्र यौधेयी इति रूपं भवति। यदा तु अत्र अयः लुक् स्यात् तदा ढ ग्रहणे ङीपि सति उदात्तनिवृत्तिस्वरः अत्र स्यात्। एवं रूपेण कैयटः अपि एतस्य व्याख्यानं विदधाति। अत्र एतस्य पादस्यापि अत्र पूर्णता अद्य भवति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।